நமஸ்காரம் நாம் இப்போது ஸ்ரீ லக்ஷ்மி சகஸ்திரத்திலே பன்னிரெண்டாவது ஸ்தவகமான உற்சவ ஸ்தவகம் சேவிக்கிறோம் அதற்கு முன்னால் ஸ்ரீ நிகமாந்த ஸ்ரீ ஸ்ரீஸ்ருதி ஸ்லோகம் ஒன்று சேவிக்கிறோம் செய்திக்கிறோம் வாங்மயம் விபூதி குசுமதனுஷ நித்யம் மே எஸ்ம் நித் நயனேக மகேந்திர பத்ம தாசா ரோலே சைத் இப்பொழுது ஸ்ரீலக்ஷ்மி சகசத்திலே பன்னிரெண்டாவது ஸ்தபகமான உற்சவஸ்தபகம் செய்விக்கப் போகிறோம் ஒன்று முதல் இருபத்தி ஐந்து வரை விக்கா விஷ்ணு பத் விலோக்கா விபுளான் உத்சாச்சா விதன்வத்தை விக்கிவா சாஹா விஷ்ணு பத் விலோக்கா विपुलान् उत्सवान् यस्य विरिञ्चाद्या वितन्वते विधिशिवप्रमुखा विबुधेश्वराः विविधमच्युतपत्नी अकलयन् सकलश्च शरीरिणो निरवधीरवधीरयितुं व्यदाः निरुपमं युवयो शुभमुत्सवं जननि लोकयितुं धृतकौतुक उपगता किल कापि परा त्वरा पुरवदूरवदूतगृहक्रिया जननि सत्वरसङ्क्रमसम्प्रमे चरणतपतितौ मणिनूपुरौ तव महोत्सवभूभजनोन्मिषत् कुतुकया दुखया जितनादृतौ तव महे गतिमांस्य कुशा वितिरुषा चलिता सुरमे परा अनुगृहीततरचलनिर्गणन् नवसरा वसराद्ययभीरुका श्रुतभवन्महावाद्यरवाजवात् पतिरमे चलिताभरणस्वनैः श्रितरुतेन्दरितेऽस्मि सुवञ्चितेति अपरयापरया हसिता वधूः महमहीभजनोत्कलिका कृतधृतगतिश्लतपुष्पशराभरा कृतवतीव मुदा कुसुमाञ्जलिं तव रमे वरमे कलमध्यमा महजुषस्तव देवि सिशे भिशा दिशति मन्तगतेरपि सद्गतिं तदिह दिव्यगतिं वितरिष्यसि त्वम् अमले ममलेकदुरा सदा अपि च काङ्क्षमनप्रभवं जबं चरणयोरपि काचनसादरा कलयितं भवतीं कलशाम्बुदेहे दुहितरं हितरम्यमहोत्सवा जननितामरसोधरसोधर श्रियम् अवेक्य सविस्मयम् उत्सवे न तत्त्रुपूर्णरदैवतयोषितः शुभवतीं भवतीं सहसौरिणा प्रियतम् अर्पितया वकपाधया तव महोत्सवपूर्णयया स्त्रिया धृतमघामिपदो पदोर्न परं धृतः कुपितयापि अविवृषाचलमापततां धृतं तव रमे परमोत्सवलिप्सया अजनिनोपदिभि समयाद्ययो दिविशतां विशतान्तरितैरपि प्रसृमराकरधूपरम्परा सुरभिता शुभदीपसदा धृता त्रियुगपत्नी तवोत्सवभूमयः सुरसयं रसयन्ति सविस्मयम् तव महप्रदिनन्दनकम्पितैः सुरधरो शिखरैः स्वयमीरिताः जननि वेङ्कटशैलमभूषयन् सुमनसो मनसो हरणक्षमा शुभतराभरणाभरणात्मना रुचितरङ्गपि सङ्गितसत्मना जननि सार्तयसे मरुता महोत् स वपुषा वपुषा निरीशादृशः मधुजिता समम् उत्सवमण्टपे चितवतीं भवतीम् अवलोकितुम् अपि रुचिः पुनराप्तकुदूकलैः निजगृहे जगृहे न वधूजनैः अतिमहोत्सवम् अर्णवकन्यके परमभक्तिजुषां प्रणतिस्तव तनुधनुर्लतया सुदृशां गुरु स्तनदया नतया सुकरा भवति भजनहर्षजनाट्यजवोच्छलन् मुकुटलोलमरुत्सरित् उत्थितैः जलगणैर्भवत् उत्सव मेदिनीः शिशिशिरा शीशी शिशिरा कुरुतेरमे त्रिनलयनेन विनं रसिरक्षर धृतसिन्धुमहोर्मिरुत्सवे किमपि बाध्यमदायि पदाब्जयो को न तव ता तव सामर सालये तव मखे मिलिता त्रिदशी घनान न नरलोक बधू जनक त्वत् अवलोकन विस्मयतो यतो जननि मे न निमेषम अवापसः प्रणयिना सामं उत्सव मंडपे चितती प्रणनीन तव हरिगि हरिपत्नीसमाश्रिता नोपयुस्पृहाम भवती कमले स्व अभीखस्थण अघ्रतक अभिसुरेश्वसुरेषु नरेषु वा सिरसिको रसिको न तदे अञ्जलिम् अतिमहोत्सवम् अप्सरसां गणैः सह रमे परभक्तिजुषस्त्वयि पुळगिनः कलगद्गदगीतयो मुनिजनानिजनाट्यम् अदर्शयन् उपगतोत्सवदिव्यगृहाङ्गणकः कमलवासिनि संयमिनां गणकः निगमसौरभसोपनयास्तुतिं सहि गिरा हि गिरवकरोत्तव मधुविरोधिपुरन्द्रिमहोत्सवे शुभगणकृता किल मालिका तव मयि तव गैस्तव गैर्गिराम् இருபத்தி ஆறு முதல் ஐம்பத்தி ஐம்பது ஸ்லோகம் வரை அடுத்த வீடியோவிலே சேவிக்கலாம்